मम निकामं हिमाद्रे ललाटे पदे चैव सिन्धु हिमाद्रे ललाटे पदे चैव सिन्धु प्रियं भारतं सर्वथा दर्शनीयं प्रियं भारतं सर्वथा दर्शनीयं धनानां निधानां धरायां प्रदानं धनानां निधानां धरायां प्रदानम् इदं भारतं देवलोकेन तुल्यम् इदं भारतं देवलोकेन तुल्यं यशो यस्य शूद्रं विदेशेषु गीतं यशो यस्य शूद्रं विदेशेषु गीतं प्रियं भारतं तत्सदा रक्षणीयं प्रियं भारतं तत्सदा रक्षणीयम् अनेके प्रदेशा अनेके च वेशा अनेके प्रदेशा अनेके च वेशा अनेकानि रूपाणि भाषा अनेका अनेकानि रूपाणि भाषा अनेका परं यत्र सर्वे वयं भारतीयं परं यत्र सर्वे वयं भारतीयं प्रियं भारतं तत्सदा पूजनीयं प्रियं भारतं तत्सदा पूजनीयं वयं भारतीय स्वदेशं नमामः वयं भारतीय स्वदेशं नमामः परं यत्र सर्वे वयं भारतीयं तदर्थं जीवनं चार्पयामः तदर्थं जीवनं चार्पयामः प्रियं भारतं मे सदा वन्दनीयं प्रियं भारतं मे सदा वन्दनीयं धन्यवाद।